शीघ्रं निद्रां करोतु। श्वः प्रातः शीघ्रम् उत्तिष्ठतु। शीघ्रं वा? श्वः तु विरामः अस्ति। आम्, शीघ्रमेव। 5 आरतिं कुर्मः। किमर्थम्? श्वः नरकचतुर्दशी किल। नरक किम्? नरकचतुर्दशी। पुरा श्रीकृष्णः नरकासुरः इति राक्षसस्य वधं कृतवान्। अतः नरकचतुर्दशी आचरामः। श्रीकृष्णस्य आगमनानन्तरं तस्य माता अभ्यङ्गस्नानं कारयित्वा नूतनवस्त्राणि धारयित्वा विजयोत्सवम् आचरितवती। अतः वयमपि आरतिं कृत्वा अभ्यङ्गस्नानं कृत्वा मधुरं खादामः। ओ अस्तु, परश्वः किम् अस्ति? परश्वः अमावास्यतिथिः अस्ति। तस्मिन् दिने लक्ष्मीपूजां कुर्मः। अस्तु,